जय श्री परमात्मा ने नमः। अथ द्वितीय अध्याय, दूसरा अध्याय। संजय उवाच। गीता प्रबोधिनी। संजय उवाच। तम तथा कृपयाविष्टम् अश्रुपूर्णाकुले क्षणं विसीदन्तमिदं वाक्य मुवाच मधुसूदन। श्रीभगवान् उवाच। कुतस्त्वा कस्मलमिदं विस्मे समुपस्थितम् अनार्यजुष्टं स्वर्गं कीर्तिकरम् अर्जुनं क्लेब्यं मा संगमः पार्थ नित्यत्युपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तवोत्तिष्ठ परन्तप। अर्जुन उवाच। कथं विस्मय्यं शाङ्के द्रोणं च मधुसूदन ईशुभिः प्रतियोतयिष्यामि पूजाहारवरिसूदन। गुरुन् हत्वा हि महानुभावान् श्रेयो भोक्तुं भिक्षाम्पि यलोके हत्वार्थकामास्तु गुरूनिहेव भुञ्जीय भोगान् रुधिरे प्रदीप्तान् न चेतदिघ्न कतरन्नो गरीयो यद्यां यजेम यदि वा नो जयेयु यानेव हत्वा न जिजीविषामां स्थितः का प्रमुखे धार्तराष्ट्रा का पर्णदोषो पैतस्वभावा पृच्छामि त्वां धर्म सम्मूढचेता यस्ते ईशानि चितं ब्रूहि तन्मे शिष्यस्तेयं साधि मां त्वां प्रपन्नं न हि प्रपश्यामि ममापनुद्दादय चोक्तमुच्चोषणमिन्द्रियाणाम् अवाप्य भूमा वसप्तमद्यं राज्यं सुराणामपि चाधिपत्यम्। संजय उवाच। एवं मुक्त्वा ऋषिकेशं गूढाकेशा परन्तपा नयो तस्य इति गोविन्द मुक्त्वां तूष्णीं बभूव। तमुवाच ऋषिकेशा प्रहसन्निव भारता सेनयोर्योर्भयोर्मध्ये विसीदन्तमिदं वचा। श्री भगवान् उवाच। अशोच्यान्नशोचस्त्वं प्रज्ञावादश्च भाससे गतासून्गतासूश्च नानुशोचन्ति पंडिता नित्वेवाह्यं जानु न त्वेवाह्यं जातु नासं न त्वं ने मे जनाधिपा न चैवे न भविष्यामः सर्वे वयमतामर परम् देहिनोऽस्मिन् देहे कौमारं यौवनं जरा तथा देहांतर प्राप्तिर्धीरस्तत्र न मुह्यति मात्रा स्पष्टास्तु कौन्तेय शीतोष्ण सुख दुःखदा आगमापायिनो नित्या स्थान स्थितिक्षौ भारत यं हि न व्यतीयन्ते ते पुरुषं पुरुषर्षभा समदुःख सुखं धीरं सोऽयं मृत्वाप्य कल्पते नासतो विद्यते भावो ना भावो विद्यते सता उभयोरपि दृष्टोऽयन्त स्तवन्यो तत्त्वदर्शिभिः अविनाशी तु तद्विद्वि येन सर्वमिदं ततं विनाशमव्यस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहा नित्यस्य उक्ता शरीरिणा अनाशिनो हि प्रमेयस्य तस्मायुध्यस्व भारत य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतु नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन्नायं भूत्वा भवितवा न भूया अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं न एनमजभव्यं कथं स पुरुषः पार्थकं घातयन्ति हन्तिकं वांसांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि नन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावका न चीनं क्लेदयन्तापो न शोषयति मारुता अच्छेदोऽयं दायोऽयं क्लेदो हि शोष्य एव च नित्यः सर्वगतः स्थाणु चलोऽयं सनातनः अभक्तोऽयं चिन्तोऽयं विकार्योऽयं मुच्यते तस्मादेवं विदित्वेनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यते मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि
जातस्य हि ध्रुव मृत्युर्ध्रुवं जन्म मृतस्य च तस्मात् परिहार्यर्थे न तुम शोचितुमर्हसि। अभक्त्यादीनि भूतानि भक्तिमध्यानि भारत अभक्तनिधनान्येव तत्र का परिदेवना। आश्चर्यवत् पश्यति कश्चिदेन माश्चर्यवद्धति तथैव चान्या आश्चर्यवच्चेन्मन्याः शृणोति श्रुत्वाप्येनं वेदन चैव कश्चित् देहि नित्यं वदोऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न तुम शोचितुमर्हसि। स्वधर्ममपि चावेक्ष्य नैविकम्पितुमर्हसि धर्माब्धियुद्धात् श्रेयो क्षत्रियस्य न विद्यते। यदृच्छया चोपपन्नं स्वर्गदारं पाव्रतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् अथ चेत्त्वमिमं धर्मं संग्रामं न करिष्यसि। ततः स्वधर्मकीर्तिं च हित्वा पापं वापस्यसि। अकीर्ति चापि भूतानि कथिष्यन्ति तेभ्याम् अकीर्ति चापि भूतानि कथयिष्यन्ति तेभ्यां संभावितस्य च कीर्तिर्मरणादतिरिच्यते। भयाद्रणादुपरतं मत्स्यन्ते त्वां महारथा येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम्। अवाच्यवादश्च बहुन् वदिष्यन्ति त्वाहिता निन्दस्तौ सामर्थ्यं ततो दुःखतरं नो किम्। हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युध्याय कृतनिश्चयः। सुख दुःखे समे कृत्वा लाभालाभो जया जयो ततो युध्याय युज्यस्व नैव पापं वापस्यसि। एषा ते विहिता सांख्ये बुद्धिर्योगे त्विमां शृणु बुद्धया युक्तो यया पार्थ करं बद्धं प्रहस्यसि। नेहाभिकं नाशोऽस्ति प्रत्यवायो निविद्यते स्वल्पमपश्य धर्मस्य त्रायते महत्तो भयात्। व्यवसायात्मिका बुद्धि रेकेय कुरु नन्दन बहुशाखा भान्ताश्च बुद्धयो व्यवसायिनाम्। यामिमां पुष्पितां वाचं प्रबद्धन्त विपश्चिताः वेदवादरताः पार्थ नान्यदस्ति निवादिनः। कामात्मनः स्वर्गपरा जन्म कर्म फलप्रदां क्रिया विशेष बहुलां भोगेश्वर्यगतिं प्रति। भोगेश्वर्य प्रसक्तानां तया प्रहतचेतसां व्यवसायात्मिका बुद्धि समाधो निविधीयते। त्रिगुण्य विषया वेदा निस्त्रिगुणो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो नियोगक्षेम आत्मवान्। यावानर्थ उदापाने सर्वतः सम्पल्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानता। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफल हेतुर्मा ते संगोऽस्तकर्मणि योगस्थः कुरु कर्माणि संगं त्यक्त्वा धनञ्जया सिद्ध-सिद्धयो समो भूत्वा समत्वयोग उच्यते। दूरेण व्यवहारं कर्म बुद्धियोगा धनञ्जया बुद्धो शरणं विच्य कर्मणा फलहेतवा। बुद्धियुक्तो जहाति उभे सुकृत दुष्कृते तस्माद्योगाय युज्यस्व योग कर्मसु कौशलम्। कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणा जन्म बंध विनिर्मुक्ता पदं गच्छन्ति नामयम्। यदा तु मोहे कलीलं बुद्धिर्व्यतिरिष्यति तदा गन्तासि निर्वेदं सोत्भयस्य सुतस्य च। श्रुतिप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धि तदा योग वापस्यसि। अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशवा स्थितिः किं प्रभासेन किमासीत् व्रजेत किम्।
श्रीभगवान् उवाच प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान् आत्मन्येवात्मना तुष्टा स्थितप्रज्ञस्य दोच्यते। दुःखेष्वनुद्विग्नमनः सुखेषु विगतस्पृहा वीतरागभयक्रोधा स्थितिधीर्मिर्निरुच्यते। ये सर्वत्र विस्नेहस्तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। यदा संघर्ते चायं कुर्मो अंगानि सर्वसा इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽयपस्य परमं दृष्ट्वा निवर्तते। हितो हेपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वसेहि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। ध्यायतो विषयान् पुंसा संगस्तेषुऽपि जायते संगात् संजायते कामः कामात् क्रोधो विजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धि नाशात् प्रणश्यति। रागद्वेषवियुक्तेस्तु विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति। प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो व्यासु बुद्धि पर्यवतिष्ठते। नास्ति बुद्धिर्युक्तस्य न चायुक्तस्य भावना न चाभावयता शान्तस्य कुतः सुखम्। इन्द्रियाणां हि चरतां यन्मनो अनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावमिमाम्बसि। तस्मादस्य महाबाहो निगृहीतानि सर्वसा इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। या निशा सर्वभूतानां तस्यां जागृति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुने। आपूर्यमाणं मचलं प्रतिष्ठं समुद्रमापा प्रविशन्ति यद्यत् तद्यत् कामायं प्रविशन्ति सर्वे से शान्तिमाप्नोत् न कामकामी विहाय कामन्य सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः शान्तिमधिगच्छति। एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वा शामन्त कालेऽपि ब्रह्मनिर्वाणं रक्षति। ओम तत् अतिथि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे सांख्ययोगो नाम द्वितीयोऽध्याय। कृष्णार्पणमस्तु। हरि शरणं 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 हरि शरणं